धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः नारायणः प्राह्णौदात्तशक्तिर्मध्यम् दिने विष्णुरविन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायम् त्रिधामावतु माधवो माम् दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यम् प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रम् युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तम् दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षम् यथा वातसखो हुताशः गदे एष निस्पर्शन विस्फुलिङ्गे निष्पिण्ड्य निष्पिण्ड्यजित प्रियासि कूष्माण्ड वैनायक यक्ष रक्षो भूतग्रहंश्चूर्णय चूर्णयारिन् त्वम् यातु धान